श्री शिव महिम्न स्तोत्रम् महिम्न पारं ते परम विदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः अथावाच्य सर्वस्वमतिपरिणामावधिगृणन् ममाप्येष स्तोत्रे हरनिरपवादः परिकरः अतीतः पन्थानम् तव च महिमा वाङ्मनसयोः अतद्व्यावृत्यायम् च गीतमभिधत्ते श्रुतिरपि स कस्य स्तोतव्यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः मधुस्फीता वाचः परममममृतम् निर्मितवतः तव ब्रह्मन् किम् वागपि सुरगुरोर्विस्मयपदम् मम त्वेताम् वाणीम् गुणकथन पुण्येन भवतः गुणामीत्यर्थेऽस्मिन् पुरमथन बुद्धिर्व्यवसिता तवैश्वर्यम् यत्तज्जगदुदय रक्षा प्रलयकृत् त्रयी वस्तु व्यस्तम् त्रिषुषु गुणभिन्नासु तनुषु अभव्यानामस्मिन् वरद रमणीयामरमणी विहन्तुम् व्याक्रोशीम् विदधन इहैके जडधियः किमीहः किम् कायः स खलु किमुपायस्त्रिभुवनम् किमाधारो धाता सृजति किमुपादान इति च अतर्कैश्चर्ये त्वय्यनवसरदुस्थो हत धियः कुतर्कोऽयम् कांश्चिन्मुखरयति मोहाय जगतः अजन्मानो लोकाः किमवयवमन्तोऽपि जगताम् अधिष्ठातारम् किम् भवविधिरनादृत्य भवति हनीशो वा कुर्याद्भुवनजनने कस्परिकरम् यतो मन्दास्त्वाम् प्रत्यमरवरसंशेरत इमे त्रयी साङ्ख्यम् योगः पशुपतिमतम् वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमतः पथ्यमिति च रुचीनाम् वैचित्र्यादृजुकुटिलनापथजुषा ऋणामेको गम्यस्त्वमसि पयसामर्णव इव मोक्षः खड्वाङ्गम् परशुरजिनम् भस्म फणिनः कपालम् चेतीयस्तव वरदतन्त्रोपकरणम् सुरास्ताम् ताम् वृद्धिम् दधति तु भवद्भ्रू प्रणिहिताम् न हि स्वात्मा रामम् विषयमृगतृष्णा भ्रमयति ध्रुवम् कश्चित् सर्वम् सकलमपरस्त्वध्रुवमिदम् परो द्रव्याद्रव्ये जगति गदति व्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मित इव स्तुवन् जिह्रेमि त्वाम् न खलु ननु धृष्टामुखरता तवैश्वर्यम् यत्नाद्यदुपरि विरिञ्चिर्हरिरथः परिच्छेत्तुम् याता वनलमनलस्कन्धवपुषः ततो भक्तिश्रद्धाभरगुरुगृणद्भ्याम् गिरिशयत् स्वयम् तस्थेताभ्याम् तव किमनुकृतिर्न फलति अयत्नादासाद्य त्रिभुवनमवैरव्यधिकरम् दशाश्यो यद्बाहूनभृतरणकण्डूपरवशान् शिरः पद्मश्रेणीरचितचरणाम्भोरुहबले स्थिरायास्त्वद्भक्तेस्त्रिपुरहर विस्फूर्जितमिदम् अमुष्य त्वत्सेवासमधिगतसारम् भुजवनम्
बलात् कैलासेऽपि त्वदधिवसतौ विक्रमयतः अलभ्या पातालेऽप्यलसचलिताङ्गुष्ठशिरसि प्रतिष्ठाद्वय्यासीद् ध्रुवमुपचितो मुह्यति खलः यदृद्धिम् सूत्राम्नो वरद परमोच्चैरपि सती अधश्चक्रे बाणः परिजन विधेयत्रिभुवनः न तच्चित्रम् तस्मिन् वरिवसितरि त्वच्चरणयोः न कस्यावुन्नत्यै भवति शिरसस्त्वय्यवनतिः अकाण्डब्रह्माण्डक्षयचकितदेवासुरकृपा विधेयस्यासीद्यस्त्रिनयन विषम् संहृतवतः सकल्माषः कण्ठे तव न कुरुते न श्रियमहो विकारोऽपि श्लाघ्यो भुवनभयभङ्गव्यसनिनः असिद्धार्था नैव क्वचिदपि स देवासुरनरे निवर्तन्ते नित्यम् जगदि जयिनो यस्य विशिखाः स पश्यन्नीषत्वामितरसुरसाधारणमभूत् स्मर स्मर्तव्यात्मा न हि वशिशुपत्यः परिभवः महीपादाघाताद्रजति सहसा संशयपदम् पदम् विष्णोर्भ्राम्यद्भुजपरिघरुग्नग्रहगणम् मुहुर्द्यौर्द्यौस्त्यम् याद्यनिभृतजटाताडिततटा जगद्रक्षायै त्वम् नटसि ननु वामैव विभुता दियद्व्यापी तारागणगुणितफेनोद्गमरुचिः प्रवाहो वाराम्यः पृषद लघुदृष्टः शिरसि ते जगद्वीपाकारम् जलधिवलयम् तेन कृतमिति अनेनैवोन्नेयम् धृतमहिमदिव्यम् तव वपुः रथः क्षोणीयन्ता शतधृतिरगेन्द्रो धनुरथः रथाङ्गे चन्द्रार्कौ रथचरणपाणिः शरयिति दिदक्षोऽस्ते कोऽयम् त्रिपुरतृणमाडम्बरविधिः विधेयैः क्रीडन्त्यो न खलु परतन्त्राः प्रबुधियः हरिस्ते साहस्रम् कमलबलिमाधाय पदयोः यदेको नेतस्मिन् निजमुदहरन्नेत्रकमलम् गतो भत्युद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणाम् रक्षायै त्रिपुरहर जागर्ति जगता क्रतौ सुप्ते जाग्रत्वमसि फलयोगे क्रतुमताम् क्व कर्म प्रध्वस्त्वम् फलदि पुरुषाधारदनदे अतस्त्वाम् सम्प्रेक्ष्य क्रतुषु फलदान प्रतिभुवम् श्रुतौ श्रद्धाम् बद्ध्वा दृढपरिकरः कर्म सुजनः क्रिया दक्षो दक्ष क्रतुपदिरधीशस्तनुभृता ऋषीणामार्दिज्यम् शरणद सदस्याः सुरगणाः क्रतुर्भ्रंशत्वत्तः क्रतुफलविधानव्यसनिनः ध्रुवम् कर्तुश्रद्धा विदुरमभिचाराय हिमखाः रजानाथम् नाथ प्रसभमभिगम् स्वाम् दुहितरम् गतम् रोविभूताम् रिरमयिषु मृष्यस्य वपुषा धनुष्काणेर्यातम् दिवमपि सपत्राकृतममुम् त्रसन्तम् तेद्यापि त्यजदि न मृगव्याधरभसः स्वलावण्या शंसाधृतधनुषमह्नाय तृणवत् पुरः प्लुष्टम् दृष्ट्वा पुरमथन पुष्पायुधमपि यदि स्त्रैणम् देवी यमनिरददेहार्धघटनात् अवैति त्वामद्धा बदवरदमुग्धा युवतयः श्मशानेष्वाक्रीडा स्मरहर पिशाचाः सहचरा
चिताभस्मालेपस्रगपि नृकरोटी परिकरः अमङ्गल्यं शीलं तव भवतु नामैवमखिलम् तथापि स्मर्तॄणां वरद परमं मङ्गलमसि मनः प्रत्यक्षित्ते सविधमवधायात्तमरुतः प्रहृष्य द्रोमानः प्रमदसलिलोत्सङ्गितदृशः यदा लोक्याह्लादं हृदयिव निमज्जामृतमये दद्यन्तस्तत्त्वं किमपि अविनस्तत् किल भवान् त्वमर्कस्त्वं सोमस्त्वमसि पवनस्त्वं हुतवहः त्वमापस्त्वं व्योम त्वमुधरणिरात्मा त्वमिति च परिच्छिन्नमेवं त्वयि परिणता बिभ्रति गिरम् न विद्मस्तत्तत्त्वं वयमिह तु यत्त्वं न भवसि त्रयीं तिश्रो वृत्ति स्त्रिभुवनमथो त्रीणपि सुराण् अकाराद्यैर्वर्णैस्त्रिभिरभिदधत्तीर्न विकृति तुरीयं ते धामध्वनिभिरवरुन्धानमणुभिः समस्तं व्यस्तं त्वां शरणद गृणाद्योमिति पदम् भवः शर्वो रुद्रः पशुपतिरथोऽग्रः सह महान् तथा भीमेशानाविति यदविधानाष्टकमिदम् अमुष्मिन् प्रत्येकं प्रविचरति देव श्रुतिरपि प्रियायास्मै धाम्ने प्रणिहित नमस्योऽस्मि भवते नमो रेधिष्ठाय प्रियदवदभीष्टाय च नमः नमः क्षोधिष्ठाय स्मरहरमहिष्ठाय च नमः नमो वर्षिष्ठाय त्रिनयनयभीष्टाय च नमः नमः सर्वस्मै ते तदिदमति सर्वाय च नमः बहुलरजसे विश्वोत्पत्तौ भवाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः जनसुखकृते सद्वोद्रिक्तौ मृळाय नमो नमः प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः कृशपरिणति चेतः क्लेशवश्यं क्वचेदम् क्व च तव गुणसीमोल्लङ्घिनी शश्वदृद्धिः इति च किदममन्दीकृत्य मां भक्तिराधात् वरदचरणयोस्ते वाक्यपुष्पोपहारम् असितगिरिसमं स्यात् कज्जलं सिन्धुपात्रम् सुरतरुवरशाखालेखनीपत्रमुर्वी लिखति यदि गृहीत्वा सारदा सर्वकालम् तदपि तव गुणानामीशपारं नयाति असुरसुरमुनीन्द्रैरक्षितस्येन्दुमौलेः ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगणवरिष्टः पुष्पदन्ताभिधानः रुचिरमलघुवृत्तैः स्तोत्रमेतच्चकार अहरहरणवद्यं धूर्जटे स्तोत्रमेतत् पठति परमभक्त्या शुद्धचित्तः पुमान् यः स भवति शिवलोके रुद्रतुल्यस्तथात्र प्रचुरतरधनायुः पुत्रवान् कीर्तिमांश्च महेशान्नापरो देवः महिम्नो नापरा स्तुतिः अघोरान्नापरो मन्त्रः नास्ति तत्त्वं गुरोः परम् दीक्षादानं तपस्तीर्थम् ज्ञानं यागादिकाः क्रियाः महिम्नस्तव पाठस्य
कलां नारदन्ति षोडशी कुसुमदशन नामा सर्वगन्धर्वराजः शिशुशशधर मौळेर्देवदेवस्य दासः स खलु निजमहिम्ना भ्रष्ट एवास्य रोषात् श्रवणमिदमकार्षी दिव्य दिव्यं महिम्नः सुरगुरुमभिपूज्य स्वर्गमोक्षैकहेतुम् पठति यदि मनुष्यः प्राञ्जलिर्नान्यचेताः व्रजति शिवसमीपम् किन्नरैस्तूयमानः स्तवनमिदमभोगम् पुष्पदन्तप्रणीतम् आसमाप्तमिदम् स्तोत्रम् पुण्यम् गन्धर्वभाषितम् अनौपम्यम् मनोहारी सर्वमीश्वरवर्णनम् इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः अर्पिता तेन देवेशः प्रीयताम् मे सदा शिवः तव तत्त्वम् न जानामि कीदृशोऽसि महेश्वर यादृशोऽसि महादेव तादृशाय नमो नमः एककालम् द्विकालम् वा त्रिकालम् यः पठेन्नरः सर्वपापविनिर्मुक्तः शिवलोके महीयते श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल्बिषहरेण हरप्रियेण कण्ठस्थितेन पठितेन गृहस्थितेन सुप्रीणितो भवति भूतपतिर्महेशः